Jai Shri Krishna. The 18th Dashakam is composed in the Vrittam called Praharshini. It has 13 letters in each pada. जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नाम यद्दोषव्यतितमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितकठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौगे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दतोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातभृतुरिति तापसोपदिष्टैः सूताद्यै परिणुतभाविभूरिवीर्यः वेनात्याकबलितसम्पदन् धरित्रीम् आक्रान्तान्निजधनुषा समामकार्षीः भूयस्तान्निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नाधीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्त्वम् आत्मानै यजति मखैस्त्वयि त्रिधामन्ने आरब्धे शततमवाजिमेधयागे स्पर्धालुष्यतमकयेत्यनीचवेषः हृत्वाश्वन्थवतनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षतास्त्वयं स्वम् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्टाः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्भृतुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेगवासिन्. Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.